श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो यदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्योः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यं गन्धः पृथिव्यां च तेज चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय मत्त एवेति तान् विद्धि न तवां तेषु ते माययि। त्रिभिर्गुणमयैर्भावे रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामे भयपरं वयम्। देवी हैष गुणमयी मम माया दुरत्यया मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबध्यन्ते नराधमा मायायापहृतज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय। उदारा सर्वैवेति ज्ञानी त्वात्मैव मे मत्तमा आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामे सते सतेऽर्थज्ञानः प्रबध्यन्तेऽन्यदेवता तं तं नियममस्थाय प्रकृत्या नियतः सव्या। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां यद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तः स तस्याराधनमीहते लभते यततः कामान् मयवीतानि तान्। अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं
मन्यन्ते मां बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृता। मूढोऽयं नाभिजानाति लोको मामजं वयम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते ब्रह्मत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम्। साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा। श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च। अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो यदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्योः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यों गन्धः पृथिव्यां च तेज चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय। मत्त एवेति तान् विद्धि न तवां तेषु ते माययि। त्रिभिर्गुणमयैर्भावे रेभि सर्वमिदं जगत्। मोहितं नाभिजानाति मामे भयपरं वयम्। देवी हैष गुणमयी मम माया दुरत्यया। मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबध्यन्ते नराधमा। मायायापहृतज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते।
प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय उदारा सर्वे वेत्ते ज्ञानी त्वात्मेव मे मत्तम आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभा कामे सते सतेऽर्थज्ञानः प्रबद्धन्तेऽन्यदेवता तं तं नियममस्थाय प्रकृत्या नियतः सव्या यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्तः स तस्याराधनमीहते लभते यततः कामान् मयवीतानि तान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावं जानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मामजं वयं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते ब्रह्मत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम् साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकारीत्ययं मे भिन्ना प्रकृतिरष्टधा अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्यः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यं गन्धः पृथिव्यां च तेज चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि
तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय मत्त एवेति तान् विद्धि न तवां तेषु ते मयि। त्रिभिर्गुणमयैर्भावे रेभि सर्वमिदं जगत् मोहितं नाभिजानाति मामे भय परं वयम्। देवी हैष गुणमयी मम माया दुरत्यया मामेव ये प्रबद्धन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबद्धन्ते नराधमा मायायापहृतज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय। उदारा सर्व एवेति ज्ञानी त्वात्मैव मे मत्तमा आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभा। कामे सते सतेऽर्थज्ञानः प्रबद्धन्तेऽन्यदेवता तं तं नियममस्थाय प्रकृत्या नियतः सव्या। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तः स तस्याराधनमीहते लभते यततः कामान् मयवीतानि तान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावं जानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मामजं वयम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते ब्रह्मत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम्। साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा। श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु
खं मनो बुद्धिरेव च। अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो यदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्योः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यं गन्धः पृथिव्यां च तेज चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्मविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय। मत्त एवेति तान् विद्धि न तवां तेषु ते माययि। त्रिभिर्गुणमयैर्भावे रेभि सर्वमिदं जगत्। मोहितं नाभिजानाति मामे भयपरं वयम्। देवी हैष गुणमयी मम माया दुरत्यया। मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबध्यन्ते नराधमा। मायायापहृतज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय। उदारा सर्व एवेति ज्ञानी त्वात्मेव मे मत्तमा। आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामे सते सतेऽर्थज्ञानः प्रबध्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियतः सव्या। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति। तस्य चलां यद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तः स तस्याराधनमीहते। लभते यततः कामान् मयवीतानि तान्। अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः। परं भावं जानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृता। मूढोऽयं नाभिजानाति लोको मामजं वयम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्यानि च भूतानि माम तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं
सर्गे यान्ति प्रन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते भ्रमत्वेद्विदुःकृत्सन् मध्यात्मं कर्म चाखिलम्। साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा। श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च। अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो यदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्योः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यों गन्धः पृथिव्यां च तेज चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय मत्त एवेति तान् विद्धि न तवां तेषु ते माययि। त्रिभिर्गुणमयैर्भावे रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामे भयपरं वयम्। देवी हैष गुणमयी मम माया दुरत्यया मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबध्यन्ते नराधमा। मायायापहृतज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय। उदारा सर्व एवेति ज्ञानी त्वात्मैव मे मत्तमा। आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामे सते सतेऽर्थज्ञानः प्रबध्यन्तेऽन्यदेवता। तं तं नियममस्थाय प्रकृत्या नियतः सव्या।
यो यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तः स तस्याराधनमीहते लभते यततः कामान् मयवीतानि तान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मामजं वयम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते भ्रमत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम्। साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा। श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यदं धारयते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्योः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यं गन्धः पृथिव्यां च तेज चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चय मत्त एवेति तान् विद्धि न तवां तेषु ते माययि। त्रिभिर्गुणमयैर्भावे रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामे भयपरं वयम्। देवी हैष गुणमयी मम माया दुरत्यया
मामेव ये प्रबद्धन्ते मायामेतां तरन्ति ते। नामां दुष्कृतेन मूढा प्रबद्धन्ते नराधमा मायायापहृतज्ञाना आसुरं भावमाश्रिता चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय उदारा सर्वे वेत्ते ज्ञानी त्वात्मेव मे मत्तमा आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभा कामे सते सतेऽर्थज्ञानः प्रबद्धन्तेऽन्यदेवता तं तं नियममस्थाय प्रकृत्या नियतः सव्या यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां यद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्तः स तस्याराधन्मीहते लभते यततः कामान् मयवीतानि तान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावं जानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मामजं वयं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति प्रन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते ब्रह्मत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम् साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा श्रीभगवानुवाच मया सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा ने भूयोऽन्यच् ज्ञातव्यं वशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कारीत्ययं मे भिन्ना प्रकृतिरष्टधा अपरेमितसत्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव
रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्यः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यं गन्धः पृथिव्यां च तेज चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामस्मि भर्तर्षभ ये चैव सात्विका भावा राजसास्तामसाश्चय मत्त एवेति तान् विद्धि न तवां तेषु ते माययि त्रिभिर्गुणमयैर्भावे रेभि सर्वमिदं जगत् मोहितं नाभिजानाति मामे भय परं वयं देवी हैष गुणमयी मम माया दुरत्यया मामेव ये प्रबद्धन्ते मायामेतां तरन्ति ते नामां दुष्कृतेन मूढा प्रबद्धन्ते नराधमा मायायापहृतज्ञाना आसुरं भावमाश्रिता चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुर्थार्थी ज्ञानी च भर्तर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रिय उदारा सर्व एवेति ज्ञानी त्वात्मेव मे मत्तमा आस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभा कामे सते सतेऽर्थज्ञानः प्रबद्धन्तेऽन्यदेवता तं तं नियममस्थाय प्रकृत्या नियतः सव्या यो यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्तः स तस्याराधन्मीहते लभते यततः कामान् मयवीतानि तान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावं जानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मां जं वयं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति प्रन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रिते यतन्ति ये ते भ्रमत्वेद्विदुकृत्सन् मध्यात्मं कर्म चाखिलम् साधिभूतादिदेवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु
ब्रह्म विद्यां योगशास्त्रे हरि ओम तत्सत्।